श्रीविष्णु अष्टोत्तरशतनामस्तोत्रमु वासुदेवं हृषीकेशं वामनं जलसायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकांतकम् अव्यक्तं शाश्वतं विष्णुं अनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं येगन यज्ञेशं यज्ञवाहनम् येगन चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालग्नं त्रिमूर्तिं नन्दकेश्वरम् रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं श्रीसं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुम् आनन्दं वासुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमम् सकलं निष्कळं शुद्धं निर्गुणं गुणशस्वतं हिरण्यतनुसङ्कासं सूर्यायुतसमप्रभं मेघस्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितम् सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगी योगी योगीसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनम् यः पठेत् प्रातरुर्धाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवे नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणे श्रीविष्णु अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्